आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्ताश्वरधमारूढं प्रचण्डं कस्य पाद्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं णमाम्यहम् बृंहितम् तेजः पुञ्जञ्च वायुमाकाशमेव च प्रभुञ्च सर्वलोकानां तं सूर्यम् प्रणमाम्यहम् बन्धूकपुष्पसङ्काशम् हारकुण्डलभूषितम् एकचक्रधरम् देवम् तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगत्कर्तारम् महातेजः प्रदीपनम् महापापहरम् देवम् णमाम्यहम् तं सूर्यं जगतां कथां नाथं ज्ञानविज्ञानमोक्षदम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् सूर्याष्टकम् पठे नित्यम् प्रणाशनम् अपुत्रो लभते पुत्रम् दरिद्रो धनवान् भवेत् अविषम् मधुपानञ्च यः करोति रवे दिने सप्त जन्म भवेद्रोगी प्रतिजन्म दरिद्रता स्त्रीतैलमधुमांसानि यस्य जेतुरवेदिने न व्याधिः शोक सूर्यलोकम् स